श्रीमद् भागवत प्रथम स्कंध अथ सप्तमोऽध्यायः। शौनक उवाच, निर्गते नारदे सूत भगवान् बादरायणः श्रुतवांस्तदभिप्रेतं ततः किमकरोद् विभुः। सूत उवाच, ब्रह्मनद्यां सरस्वत्यामाश्रमः पश्चिमे तटे शम्याप्रास इति प्रोक्त ऋषीणां सत्रवर्धनः। तस्मिन् स्व आश्रमे व्यासो बदरी शण्डमण्डिते आसीनोप उपस्पृश्य प्रणिदध्यौ मनस्स्वयं भक्तियोगेन मनसि सम्यक् प्रणिहिते मले अपश्यत् पुरुषं पूर्वं मायाञ्च तदपाश्रयां यया सम्मोहितो जीव आत्मानं त्रिगुणात्मकं परोपि मनुतेनर्थं तत्कृतं चाभिपद्यते अनर्थोपशमं साक्षाद् भक्तियोगमधोक्षजे लोकस्याजानतो विद्वांश्चक्रे सात्वतसंहितां यस्यां वै श्रूयमाणायां कृष्णे परमपूरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापः ससंहितां भगवतीं कृत्वानुक्रम्य चात्मजं शुकमध्यापयामास निवृत्तिनिरतं मुनिः। शौनक उवाच, स वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहती मे तामात्मा रामः समभ्यसत्। सूत उवाच, आत्मारामाश्च मुनयो निर्ग्रन्था अप्युरुक्रमे कुर्वन्त्यहैतु किं भक्तिमित्थं भूतगुणो हरिः। हरिर्गुणाक्षिप्तमतिर्भगवान् बादरायणिः अद्यगान्महदाख्यानं नित्यं विष्णुजनप्रियः परीक्षितोऽथ राजर्षिर्जन्मकर्मविलापनं संस्थां च पाण्डुपुत्राणां वक्ष्ये कृष्णकथोदयम्। यदा मृधे कौरवसृञ्जयानां वीरेश्वथो वीरगतिङ्गतेषु वृकोदराविद्धगदाभिमर्श भग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तुः प्रियं द्रौणिरिति स्म पश्यन् कृष्णासुतानां स्वपतांशिरांसि उपाहरद्विप्रियमेव तस्य जुगुप्सितं कर्म विगर्हयन्ति माताशिशूनां निधनं सुतानां निशम्य घोरं परितप्यमानाम् तदारुदद्वाष्पकलाकुलाक्षी तांसान्त्वयन्नाह किरीटमाली। तदा शुचस्ते प्रमृजामि भद्रे यद्ब्रह्मबन्धोश्शिर आततायिनः गाण्डीवमुक्तिर्विशिखैरुपाहरे त्वाक्रम्य यत्स्नास्यसि दग्धपुत्रा इति प्रियां वल्गुविचित्रजल्पैः ससान्त्वयित्वाच्युतमित्रसूतः। अन्वाद्रवद्दंशित उग्रधन्वा कपिध्वजो गुरुपुत्रं रथेन तमापतन्तं सविलक्ष्य दूरात् कुमारहोद्विग्नमनारथेन पराद्रवत्प्राणपरीप्सुरुर्व्यां यावद्गमं रुद्रभयाद्यथार्कः। यदा शरणमात्मानमैक्षत श्रान्तवाजिनम् अस्त्रं ब्रह्मशिरो मेने आत्मत्राणं द्विजात्मजः अथोपस्पृश्य सलिलं संदधे तत्समाहितः अजानन्नुपसंहारं प्राणकृच्छ्र उपस्थिते। ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदमभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः। अर्जुन उवाच, कृष्णकृष्ण महाबाहो भक्तानां भयंकर त्वमेको दह्यमानानामपवर्गोऽसि संसृतेः त्वमाद्यः पुरुषः साक्षादीश्वरः प्रकृतेः परः मायां विदस्य चिच्छक्त्या कैवल्ये स्थित आत्मनि स एव जीवलोकस्य मायामोहितचेतसः विदत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणं तथायं चावतारस्ते भुवो भारजिहीर्षया स्वानां चानन्यभावानामनुध्यानाय चासकृत् किमिदं स्वित्कुतो वेति देवदेव न वेद्म्यहं सर्वतो मुखमायाति तेजः परमदारुणं। श्रीभगवानुवाच, वित्थेदं द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितं नैवासौ वेदसंहारं प्राणबाध उपस्थिते न यस्यान्यतमं किञ्चिदस्त्रं प्रत्यवकर्षणं जह्यस्त्रतेज उन्नद्धमस्त्रज्ञो यस्त्रतेजसा। सूत उवाच, श्रुत्वा भगवता प्रोक्तं फाल्गुनः परवीरः स्पृष्ट्वापस्तं परिक्रम्य ब्राह्मं ब्राह्माय संदधे
संहत्यान्योन्यमुभयोस्तेजसी शरसंवृते आवृत्य रोदसी खंच ववृधातेर्कवन्हिवत् दृष्ट्वास्त्रतेजस्तु तयोस्त्रिंलोकान् प्रदहन् महत् दह्यमानः प्रजः सर्वः सांवर्तकममंसत् प्रजोपप्लवमालक्ष्य लोकव्यतिकरञ्च तं मतञ्च वासुदेवस्य संजहारार्जुनोद्वयम् तत आसाद्य तरसा दारुणं गौतमी सुतं बबन्धामर्षतां राक्षः पशुं रशनया यथा शिबिराय निनीशन्तं दाम्ना बद्ध्वा रिपुं बलात् प्राहार्जुनं प्रकुपितौ भगवानम्बुजे क्षणः मैनं पार्थार्हसित्रातुं ब्रह्मबन्धुमिमं जहि योऽसावनागसः सुप्ता नवधिन्निशि बालकान् मत्तं प्रमत्तमुन्मत्तं सुप्तं बालं स्त्रियं जडम् प्रपन्नं विरथं भीतं नरिपुं हन्ति धर्मवित् स्वप्राणान् यः परप्राणैः प्रपुष्णात्यघृणः खलः तद्वधस्तस्य हि श्रेयो यद्दोषाद्यात्यधः पुमान् प्रतिश्रुतञ्च भवता पाञ्चाल्यै शृण्वतो मम आहरिष्ये शिरस्तस्य यस्ते मानिनि पुत्रः तदसौ वध्यतां पाप आततायात्मबन्धुः भर्तुश्च विप्रियं वीर कृतवान् कुलपांसनः एवं परीक्षिता धर्मं पार्थः कृष्णेन चोदितः नैच्छद्धन्तुं गुरुसुतं यद्यप्यात्महनौ महान् अथोपेत्यस्वशिबिरं गोविन्दप्रियसारथिः न्यवेदयत्तं प्रियायै शोचन्त्या आत्मजान् हतान् तथा हृतं पशुवत्पाशबद्धमवाङ्मुखं कर्मजुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरुस्सुतं वामस्वभावा कृपया न नाम च उवाच चासहन्त्यस्य बन्धनानयनौ सति मुच्यतामुच्यतामेष ब्राह्मणो नितराङ्गुरुः सरहस्यो धनुर्वेदः सविसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धं पत्न्यास्ते नान्वगाद्वीरसुः कृपी तद्धर्मज्ञमहाभाग भवद्भिर्गौरवं कुलं वृजिनं नार्हति प्राप्तुं पूज्यं वन्द्यमभीक्ष्णशः मारोदीदस्य जननी गौतमी पतिदेवता यथाहं मृतवत्सार्ता रोदिम्यश्रुमुखी मुहुः यैः कोपितं ब्रह्मकुलं राजन्यैरजितात्मभिः तत्कुलं प्रदहत्याशु सानुबन्धं शुचार्पितं सूतुवाच धर्म्यं न्याय्यं सकरुणं निर्व्यलीकं समं महत् राजा धर्मसुतो राज्ञः प्रत्यनन्ददवचो द्विजः नकुलः सहदेवश्च युयुधानो धनञ्जयः भगवान् देवकी पुत्रो ये चान्येयाश्च योषितः तत्राहामर्षितो भीमस्तस्य श्रेयान्वध स्मृतः न भर्तुर्नात्मनश्चार्थे योहन् सुप्तां शिशुन् वृथा निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजः आलोक्य वदनं सख्युरिदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्य आततायैव धार्हणः मयैवो भयमान्मातं परिपाह्यनुशासनम् कुरु प्रतिश्रुतं सत्यं यत्तत्सान्त्वयता प्रियां प्रियञ्च भीमसेनस्य पाञ्चाल्या मह्यमेव च सूतुवाच अर्जुनः सहसाज्ञाय हरेर्हार्दमथासिना मणिं जहारमूर्धन्यं द्विजस्य सह मूर्धजं विमुच्य रशनाबद्धं बालहत्याहतप्रभं तेजसा मणिनाहीनं शिबिरान्निरप्यापयत् वपनं द्रविणादानं स्थानान्निर्यापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः पुत्रशोकातुराः सर्वे पाण्डवाः सह कृष्णया स्वानां मृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्रौणीनिग्रहो नाम सप्तमोऽध्यायः श्रीकृष्णार्पणमस्तु।